मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तत्र अस्माभिः एतावत्पर्यन्तं तत्र केषाञ्चन प्रश्नाः सन्ति तेषां समाधानं करोमि। यस्तन प्रश्नाः ये वर्तन्ते तेषां समाधानं करिष्यामि आदौ। तत्र नह्यत्र ककारे परे इति बुद्धदेवमहोदयानां तत्र प्रश्नः वर्तते। इति वाक्यस्य बोधः न जायते इत्युक्तं। नह्यत्र ककारे परे अच्कार्यं दृश्यते इति यदुक्तं तत् किम् इत्युक्ते अनुनासिकः इति निर्देशात् प्रत्याहारेषु इतां न ग्रहणम् इति ज्ञायते। एवं तत्र ककारे परे इत्युक्ते अनुनासिक इति स्पेलिंग पश्यन्तु। तत्र वर्तनी अनुपूर्वीया वर्तते। अनुपूर्वी इत्युक्ते अनुनासिक इति। तत्र अनुनासिक इत्यत्र सकारात् परम् इकारः वर्तते, अनन्तरं ककारः वर्तते। तर्हि ककारे परे अच्कार्यं न दृश्यते इत्युक्ते अयं यः ककारः सः ऋलिक् इति सूत्रे माहेश्वरसूत्रे अनुबन्धः वर्तते किल। तर्हि तत्र अनुबन्धरूपेण वर्तमानः अयं ककारः अच् प्रत्याहारे यदि अन्तर्भवेत् तर्हि अयमपि अच्त्वेन गृह्यते। तथा सति किं स्यात्? इको यणचि इति सूत्रमस्ति। इकः स्थाने यण् स्याद् अचि परे संहितायां। तर्हि ककारः यदि अच् स्यात् नाम तत्र वर्तमानत्वात् कुत्र अ इ उ न ऋलृक् ए ओ ङ ऐ औ च इति वर्तते। ए ओ ऐ औ। तर्हि तत्र ये अनुबन्धाः सन्ति तेषां ग्रहणं न क्रियते किल इत्संज्ञकानां। स एव खलु प्रश्नः। अतः ककारे परे यदि ककारः तत्र पठ्यमानः अस्ति खलु ऋलिक् इत्यत्र ककारः वर्तते, तस्य ककारस्य अच्त्वेन ग्रहणं स्यात् नाम अच् प्रत्याहारे ग्रहणं स्यात्। तर्हि अचिपरे इकारस्य यत् कार्यं भवति, अचिपरे इकारस्य यत् कार्यं भवति किं तत्? इको यणचि इति यणादेशः सः प्रवर्तेत इति। परन्तु अत्र ककारे परे अच् कार्यं न दृश्यते नाम यणादेशः न दृश्यते इति तत्र प्रतिपादितम्। अवगतं किल बुद्धदेवजी? एवम्। अनन्तरम् अपरः कश्चन प्रश्नः वर्तते अत्र। रण् इति प्रत्याहारेण एव रलयोः संज्ञा भवति। रण् इति प्रत्याहारः किमर्थं निर्मितः? कुत्र रण् इति? हयवरट् लण् इति तदेव तत्र किं कृतं? रलयो संज्ञा इत्युक्ते तत्र नकारः यः वर्तते तत्र ततः प्रागयम् अकारः तत्र लपरत्वं वक्ष्यामि इत्यादि रीत्या भाष्ये उक्तं। तत्र रेफः यः वर्तते तस्य लकारस्य च ग्रहणं तत्र लकारोत्तरति अकारस्य आनुनासिक्यं वर्तते इति उक्त्वा तत्र कृतमस्ति। तदनुगुणं रण् इति उक्तम्। अनन्तरम् अपरः प्रश्नः पूर्वस्यां कक्षायां नीचैरनुदात्त इति सूत्रपर्यन्तं पाठः सत्यम्। एवम्। अन्य सर्वे म्यूट् कुर्वन्तु इदानीं। एवं तर्हि एतावता अस्माभिः किम् अधीतं? नीचैरनुदात्तः इति नाम अच्चिति या संज्ञा विधीयते तस्य अचः त्रयः भेदाः उक्ताः। एवं स प्रत्येकम् उदात्तादिभेदेन त्रिधा भवति। नाम ह्रस्वदीर्घप्लुतरूपेण यस्य अचः त्रैविध्यम् उक्तमासीत् सः पुनरपि नाम ह्रस्वः दीर्घः प्लुतश्च
एतत् त्रितयमपि प्रत्येकं नाम ह्रस्वस्यापि भेदत्रयं दीर्घस्यापि भेदत्रयं प्लुतस्यापि भेदत्रयम् इति कृत्वा उदात्तादिभेदेन त्रिधा भवति इति तत्र उक्तमासीत्। तत्र सूत्रद्वयम् अस्माभिः उच्चैरुदात्तः नीचैरनुदात्तः इति सूत्रद्वयम् अधीतं। नाम तस्य उदात्तत्वधर्मविषये अनन्तरम् अनुदात्तत्वधर्मविषये ज्ञातम्। इदानीम् अपरा संज्ञा वर्तते काचित् स्वरितसंज्ञा इति। तद्विधः एकं सूत्रम् इदानीं तत्र लिखति समाहारस्वरितः इति। समाहारस्वरितः, समाहार इत्युक्ते समारीयते अस्मिन् इति समाहारः। समारीयते अस्मिन् इति समाहारः अधिकरणे घञि भवति बाहुलकात्। यथा तत्र प्रत्याहारः इति साधितं किल, तद्वदेव समाह्रियते अस्मिन् इति। तर्हि अयं यः स्वरितः भवति कीदृशः भवति इत्युक्ते अत्र वृत्तिं पश्यन्तु। उदात्तत्वानुदात्तत्वे वर्णधर्मौ समाह्रियेते यस्मिन् सः अच् स्वरितसंज्ञा भवति इत्युक्तम्। तत्र इदं ज्ञातव्यं। तर्हि वर्णद्वयस्य संज्ञा इति नास्ति, एक एव वर्णः उदात्तत्वरूपधर्ममपि धत्ते अनन्तरम् अनुदात्तरूपधर्ममपि धत्ते इति। एवं नाम उदात्तस्य अनुदात्तस्य ग्रहणम् अत्र तथा नास्ति। उदात्तत्वधर्मस्य अनुदात्तत्वधर्मस्य इति उच्यते। किमर्थम् इत्युक्ते पूर्वस्मिन् सूत्रे नाम पूर्वसूत्रद्वयं, ततः उदात्तत्वं नाम उदात्त इति अनुदात्त इति अनुवर्तते, अच् इति च उकालोध्रस्व दीर्घप्लुत ततः अच् इति अनुवर्तम् अस्मिन् सूत्रे। तस्मात् एतादृश अर्थः सम्पन्नः। परन्तु उदात्त इति ततः अनुवर्तते, अनुदात्त इति अनुवर्तते, उदात्तत्व इति नानुवर्तते किल। कथं तत्र उदात्तत्व इत्युक्ते यदि उदात्तः अनुदात्तश्च अच् इति उच्यते चेत् वर्णद्वयस्य सा संज्ञा स्यात्, स्वरितसंज्ञा। एवम् अतः वर्णद्वयस्य स्वरितसंज्ञा अस्ति, एकस्यैव वर्णस्य सा संज्ञा भवति, परन्तु तत्र धर्मद्वयं वर्तते। तत्र एकस्मिन् बहवः धर्माः भवितुम् अर्हन्ति। एवं यथा कश्चन देवदत्तः अस्ति, तत्र देवदत्तत्वधर्मः, सः मनुष्यः किल, तर्हि मनुष्यत्वधर्मः। छात्रः भवति चेत् छात्रत्वधर्मः, पुत्रः अस्ति कस्यचित् पुत्रत्वधर्मः इति बहवः धर्माः एकत्र भवितुम् अर्हन्ति। एकस्मिन् धर्मिणि अनेके धर्माः भवितुम् अर्हन्ति इति हेतोः एकस्मिन् अचि उदात्तत्वरूपधर्मः अनुदात्तत्वरूपधर्मस्य। तर्हि उदात्तत्वरूपधर्मः अनुदात्तत्वरूपधर्मः तत्र वर्तते एकस्मिन्नेव वर्णे इति हेतोः। सः वर्णः नाम अज्वर्णः स्वरितसंज्ञः भवति इति। एवञ्च उदात्तत्वञ्च अनुदात्तत्वञ्च उदात्तत्वानुदात्तत्वे इति। अतः धर्मपरत्वेन व्याख्यातम् एतत्। नाम पूर्वसूत्राभ्याम् उदात्त अनुदात्त इति यद् अनुवृत्तं, तस्य उदात्तत्व अनुदात्तत्व इति धर्मपरकतया व्याख्यानं कृतं। कारणं तदेव, धर्मस्य धर्मिणि अनेके धर्माः एकस्मिन् धर्मिणि भवितुम् अर्हन्ति, परन्तु अपरस्य अपरस्मिन् आरोपः न भवति। एवम् इति कारणात् अन्यथा तत्र वर्णद्वयस्य संज्ञा वक्तव्या भवेत् इति क्लेशः आसीत्। अस्तु, तर्हि एवमुक्ते धर्मद्वयस्य अत्र समाहारः वर्तते इति हेतोः अस्य स्वरितसंज्ञा उच्यते इति। तर्हि कुत्र नाम उच्चारणं कथं भवेत्, कुत्र उदात्तत्वं नाम इदानीं धर्मद्वयमपि तत्र वर्तते किल। तर्हि धर्मद्वयमपि तत्र अस्ति चेत् कियत्पर्यन्तम् उदात्तत्वरूपेण उच्चारणं, कियत्पर्यन्तम् अनुदात्तत्वरूपेण उच्चारणम् इत्युक्ते शङ्कायामस्याम् अग्रिमसूत्रं तत्र लिखति कौमुदिकारः, तस्यादितः उदात्तमर्धरस्वम् इति। तस्यादितः, तस्य नाम पूर्वसूत्रे यदुपात्तं तस्य इदानीं परामर्शः क्रियते। सर्वनामशब्दानां पूर्वपरामर्शित्वम् इति उक्तं किल अस्माभिः। अतः पूर्वस्मिन् सूत्रे
समाहारस्वरितः इति सूत्रे स्वरितस्य उपादानं कृतमिति हेतोः तस्यैव अत्र परामर्शः क्रियते तच्छब्देन। तर्हि तस्य नाम स्वरितस्य आदितः अर्धम् उदात्तं बोध्यम् इति। आदितः अर्धम् उदात्तं बोध्यम्। तर्हि तस्य उच्चारणं तथैव कर्तव्यं। प्रथम अर्धभागस्य उदात्तत्वेन ततः अनुदात्तत्वेन तत्र उच्चारणं कर्तव्यम् इति। एवम् एवञ्च तदेव लिखति तत्र ह्रस्वग्रहणम् अतन्त्रम् इति। किमर्थं तथा उक्तं? तस्यादितः उदात्तम् अर्धरस्वं, तस्य आदितः उदात्तम् अर्धरस्वम् इति अस्ति। एवं तर्हि रस्वम् इति ग्रहणम् अत्र सूत्रे कृतं। तर्हि किं यः रस्वः भवति तस्यैव अचः, नाम रस्वः यः वर्तते तस्यैव अचः किं स्वरितसंज्ञा भवति वा? दीर्घप्लुतयोः नास्ति वा? एवं नाम यः रस्वः भवति तस्यापि उदात्त अनुदात्त स्वरितः इति। अनन्तरं यः दीर्घः भवति तस्यापि उदात्त अनुदात्त स्वरितः इति। एवं प्लुतस्यापि उदात्त अनुदात्त स्वरित इति भेदाः प्रकल्पिताः सन्ति इति। अन्यथा सः प्रत्येकमपि उदात्तादिभेदेन त्रिधा इति कथं वक्तुं शक्यते? यदि रस्वविषये एव स्यात् तर्हि केवलं किं वक्तव्यमासीत्? रस्व एव उदात्तादिभेदेन त्रिधा भवति, दीर्घप्लुतश्च सामान्यतया एकैकः इति वक्तव्यमासीत् किल? परन्तु तथा नोक्तं। स प्रत्येकम् उदात्तादिभेदेन त्रिधा, सः इत्युक्ते यः ह्रस्वदीर्घप्लुतभेदेन त्रिधा उक्तः अच् वर्तते सः अच्, नाम ह्रस्वोऽपि दीर्घोऽपि प्लुतोऽपि तत्र गृह्यते। तर्हि अत्र सूत्रे ह्रस्व इत्येव उक्तं खलु इत्युक्ते ह्रस्वग्रहणम् अतन्त्रम् इति। तन्त्रं नाम प्रधानम् इत्यर्थः। एवं तन्त्रं नाम प्रधानं। तर्हि अतन्त्रं नाम अप्रधानम्। अत्र सूत्रे ह्रस्वग्रहणं यत् कृतं तद् अतन्त्रम् अप्रधानम्। अप्रधानमस्ति इत्यस्य कः अर्थः? अस्य प्राधान्यमत्र नास्ति, केवलं तत्र ग्रहणं कृतं पाणिनिना, तर्हि अविवक्षितम् इत्यर्थः इति वक्तव्यम्। एवञ्च तदेव लिखति ह्रस्वग्रहणम् अतन्त्रं स्वरितस्य। इदानीं सूत्रार्थं वर्णयति। स्वरितस्य आदौ अर्धमुदात्तं बोध्यम्, अर्धमुदात्तं बोध्यम्, अवशिष्टं यदर्थमस्ति तत् परिशेषन्याय इत्युच्यते। तत् परिशेषात् तस्य अनुदात्तत्वं वक्तव्यम्। एवं तस्मात् लिखति उत्तरार्धं तु परिशेषात् अनुदात्तम्। एवं तर्हि एतदपि अस्माभिः उक्तं। तर्हि कथं तस्य श्रवणं कथं ज्ञायते, कुत्र उदात्तत्वं कुत्र अनुदात्तत्वम् इत्युक्ते तदर्थं लिखति तस्य च उदात्तस्वरितपरत्वे श्रवणं स्पष्टम्। उदात्तस्वरितपरत्वे, यतोहि पश्यन्तु अर्धम् आदितः अर्धं तु उदात्तम्, अवशिष्टभागः अनुदात्तः किल? तस्य अनुदात्तस्य श्रवणं यदा परत्वेन अपरः वर्णः पुनः उदात्तः अथवा स्वरितः भवति चेत् स्पष्टतया ज्ञायते। यदि अनुस्यूततया कंटिन्यू प्रथमवर्णोऽपि उच्चार्यमाणः अनुदात्तः अग्रिमवर्णोऽपि अनुदात्तः, तर्हि उभयोः समानतया उच्यते, समानतया तत्र श्रुतिः भवति, तर्हि भेदः न ज्ञायते किल? अतः किं लिखितं? तस्य नाम परिशेषाद् यद् अनुदात्तमस्ति तस्य उदात्तस्वरितपरत्वे, नाम अग्रिमवर्णः यदा उदात्तः भवति अनन्तरं यत्र च स्वरितः भवति तत्र स्पष्टतया ज्ञायते अत्र किं कृतम्, अत्र अनुदात्तः वर्तते अयम् अर्धभागः इति ज्ञायते। एवम् अन्यत्र तु उदात्तश्रुतिः प्रातिशाख्ये प्रसिद्धा इति। तर्हि कुत्र एतत् सर्वं ज्ञातुं शक्यते इत्युक्ते प्रातिशाख्ये प्रसिद्धा वर्तते इयं श्रुतिः, उदात्तश्रुतिः। तदेव तत्र उदाहरणानि कानिचन लिखितानि वैदिकानि, तत्र वैदिकाः सम्यक् उच्चारयितुं पारयन्ति। क्ववोश्वाः रथानां नयेराः शतचक्रं
यो ह्यः इत्यादिषु अनुदात्तः अनन्तरम् अग्निमीळे पुरोहितम् इत्यादिषु अनुदात्तश्रुति इत्यादौ उदात्तश्रुतिः इति एतत् सर्वम् उक्तं। तत्र वैदिकविषये तु अस्माकम् अधिकं तत्र प्रवेशः नास्ति। इदानीं नाम सामान्यतया एतानि उदाहरणानि तत्र वर्तन्ते कौमुद्यां तत्र चिह्नाङ्कितं च अस्ति कथं कुत्र इति। एवञ्च एतावता किं जातं स्वरितसंज्ञा अपि उक्ता। उदात् नाम सः अच् कीदृशः आसीत् प्रथमं ह्रस्वदीर्घप्लुत इति भेदेन त्रिविधः पुनः तस्य भेदत्रयम् एकैकस्य उदात्त अनुदात्त स्वरितः तर्हि आहत्य कति भेदाः जाताः 9 3 into 3 नाम ह्रस्व उदात्तः ह्रस्व अनुदात्तः ह्रस्व स्वरितः दीर्घ उदात्तः दीर्घ अनुदात्तः दीर्घ स्वरितः प्लुत उदात्तः प्लुत अनुदात्तः प्लुत स्वरितः इति 9 भेदाः सम्पन्नाः। ह्रस्व दीर्घ प्लुत इत्येतेषां त्रयाणामपि प्रत्येकम् उदात्त अनुदात्त स्वरित नाम ह्रस्व दीर्घ प्लुत इत्येतेषाम् उदात्त अनुदात्त स्वरित रूपेण भेदत्रयं पुनः प्रकल्प्यते चेत् 9 विध भेदाः सञ्जाताः। इदानीं स नवविधोऽपि अच् कुतः इत्युक्ते पश्यन्तु तत्र अनुनासिक विषये प्रसंगः आसीत् खलु लण् सूत्रे अकारः अनुनासिकः उक्तः इति अनुनासिक संज्ञा च वक्ष्यते इति तत् इदानीम् आगच्छति क्रमेण यतोहि मध्ये ये विषयाः प्रविष्टाः नाम अचः आदौ त्रिविधभेदाः तेषाम् अवान्तरभेदाः तदुक्त्वा अनुनासिकोऽपि कश्चन भेदः किल अनुनासिक निरनुनासिक इत्यपि वक्तव्यं तर्हि लिखति स नवविधोऽपि अच् सः नवविधोऽपि अच् इत्युक्ते कीदृश कः नवविधः अच् यः अस्माभिः ह्रस्वदीर्घप्लुतभेदेन पुनः प्रत्येकम् अचः उदात्त अनुदात्त स्वरित भेदेन च नवविधः प्रकल्पितः इत्युक्ते एतावता साधितः 9 भेदाः ये साधिताः यस्य अचः सः अच् पुनरपि अनुनासिक अननुनासिक भेदेन द्विधा भवति। तत्र अनुनासिक भेदः अननुनासिक अथवा निरनुनासिक भेदः इति अनुनासिक अननुनासिकत्वाभ्यां द्विधा भवति। एवं तर्हि किं जातम् 18 भेदाः सम्पद्यन्ते ते अग्रे वक्ष्यन्ते परन्तु इदानीं प्रस्तावः कृतः अनुनासिक अननुनासिकत्वाभ्यां द्विधा भवति इति। तर्हि अनुनासिक संज्ञा केन उच्यते एतावता नैव प्रतिपादयामि। लण् सूत्रे अकारः इत्संज्ञकः भवति अनुनासिकत्वात् प्रतिज्ञानुनासिक्याः पाणिनीया इत्येतत् सर्वम् अस्माभिः उक्तम्। अनुनासिक संज्ञा केन इति एतावत् पर्यन्तं नागतमिति हेतोः दीक्षितेन इदानीं मुखनासिका वचनोनुनासिकः इति सूत्रं यत्तावत् अनुनासिक संज्ञा विधायकं भवति तस्य प्रस्तावः क्रियते। मुखनासिका वचनोनुनासिकः मुखनासिका वचनः अनुनासिकः इति द्विपदा। मुखनासिका वचनः अनुनासिकः इति कथं तत्र विग्रहः वक्तव्यः यतोहि तत्र वृत्तिं पश्यन्तु मुखसहित नासिकया उच्चार्यमाणः वर्णः अनुनासिक संज्ञः भवति इत्युक्तम्। किमुक्तं मुखसहित नासिकया उच्चार्यमाणः वर्णः इति। मुखनासिकया उच्चारयति न मुखसहित इति सहित शब्दः तत्र प्रयुक्तः। तत्र रहस्यं किञ्चित् अस्ति सूत्रे पश्यन्तु मुखनासिकावचनः इति वर्तते। इदानीं विग्रहः उच्यते चेत् भवताम् इतोपि स्पष्टतरा प्रतीतिः भविष्यति। मुखसहिता नासिका मुखनासिका मुखसहिता नासिका मुखनासिका तत्र सहित शब्दस्य शाकपार्थिवादित्वात् लोपः भवति। यथा तत्र शाकप्रियपार्थिवः शाकपार्थिव इति समासः क्रियते शाकपार्थिवादीनां
उत्तरपदलोपः वक्तव्यः इति अस्ति किल, तर्हि तत्र प्रियशब्दस्य लोपः यथा भवति तद्वत् शाकपार्थिवादित्वात् तत्र समासः ज्ञातव्यः। मुखेन सहिता मुखसहिता, मुखसहिता नासिका, मुखसहित नासिक नाम मुखसहिता नासिका मुखनासिका सहित शब्दस्य लोपः शाकपार्थिवादित्वात् मुखनासिकया। इदानीं मुखनासिका इति यत् सम्पन्नं ततः पुनः तृतीया समासः नाम कर्तृकरणे कृता बहु। मुखनासिकया वचनः मुखनासिका वचनः इति। तत्र वचनः इत्युक्ते उच्यते उच्चार्यते असौ इति वचनः। कर्मणि कर्मणि लुट् प्रत्ययः अत्र वर्तते। उच्यते उच्चार्यते असौ इति वचनः। मुखनासिकया वचनः मुखनासिका वचनः इत्युच्यते। अत्र प्रश्नः भवति किमर्थं शाकपार्थिवादिसमासः स्वीकर्तव्यः? मुखञ्च नासिका च इति वक्तुं शक्यमासीत् किल। मुखञ्च नासिका च इति वक्तुं शक्यमासीत् द्वन्द्वसमासः। परन्तु तत्र कश्चन क्लेशः वर्तते। यदि अत्र द्वन्द्वसमासः स्वीक्रियते तर्हि द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति एकवद्भावः नपुंसकत्वं च भवति। तत्र एकवद्भावविधायकं सूत्रं तत्र द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति। तर्हि प्राण्यङ्गः वर्तते खलु। प्राण्यङ्गत्वात् मुखं नासिका एतत् सर्वे प्राणिनाम् अङ्गानि। तर्हि प्राण्यङ्गत्वात् तत्र एकवद्भावः भवति, नपुंसकत्वं भवति। नपुंसकत्वं भवति चेत् ह्रस्वो नपुंसके प्रातिपदिकस्य इति मुखञ्च नासिका च मुखनासिका ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वः भवति चेत् मुखनासिक इति का इति न श्रूयते, दीर्घः न श्रूयते, ह्रस्वः श्रूयते, मुखनासिकम् इति स्यात्। तर्हि सूत्रे कथं प्रयोक्तव्यमासीत् पाणिनिना? तथा सति यदि तादृशः समासः स्वीक्रियते मुखनासिकवचनः इति वक्तव्यमासीत्। परन्तु मुखनासिकवचनः इति न स्वीकृतं, मुखनासिकावचनः इति वर्तते। अनेन किं ज्ञायते? अत्र द्वन्द्वसमासः नास्ति, शाकपार्थिवादित्वात् वक्तव्यं। तदेव स्पष्टतया यथा ज्ञायेत तदर्थं दीक्षितेनापि भाष्ये यः सिद्धान्तः वर्तते तदनुगुणमेव अत्र वृत्तिरपि लिखिता। मुखसहितनासिकया उच्चार्यमाणः वर्णः। यथा तत्र ञमङण इति ये पञ्चवर्णाः सन्ति किल, अत एव तत्र ञमङणानां नासिका इति अग्रे वक्ष्यते स्थानप्रयत्नविवेके। एवञ्च मुखसहितनासिकया उच्चार्यमाणः वर्णः अनुनासिकसंज्ञः भवति इति। तत्र एकवारं समासादिकं तत्र प्रदर्शयामि, पश्यन्तु। मुखसहिता नासिका, मुखनासिका, शाकपार्थिवादि समासः, मुखनासिकया वचनः, मुखनासिका वचनः। तत्र कर्तृकुराणे कृता बहुलम् इति तेन सूत्रेण समासः उच्यते असौ इति वचनः कर्मणि लुट् वर्तते। एवं तद्रीत्या अत्र प्रतिपादितम्। तर्हि एतावता अनुनासिकसंज्ञा केन सूत्रेण भवति इत्युक्तम्। तर्हि अनुनासिकः वर्णः कश्चन भवति, अननुनासिकः कश्चन भवति। नाम प्रत्येकमपि च अनुनासिक अननुनासिकभेदेन द्विधा भवति। तर्हि आहत्य कति भेदाः सञ्जाता इति वक्तव्यं किल इदानीं। यतोहि प्रथमं ह्रस्वदीर्घप्लुत इति संज्ञा उक्ता,
नाम भेदाः त्रयः त्रयाणामपि पुनः प्रत्येकम् उदात्त अनुदात्त स्वरित इति भेदः प्रतिपादितः आहत्य नवभेदाः सञ्जाता इदानीं पुनः नवानामपि अनुनासिक अननुनासिक इत्यनेन पुनः 9 into 2 अष्टादश भेदाः भवन्ति तर्हि अष्टादश भेदाः भवन्ति चेत् कथं तत्र वक्तव्यम् इत्युक्ते एकवारं संग्रहेण कथयामः ह्रस्व उदात्त अनुनासिक ह्रस्व उदात्त अननुनासिक एवं अनन्तरं ह्रस्व अनुदात्त अनुनासिक ह्रस्व अनुदात्त अननुनासिक एवमेव स्वरित ह्रस्व स्वरित अनुनासिक ह्रस्व स्वरित अननुनासिक ततः दीर्घः दीर्घ उदात्त अनुनासिकः दीर्घ उदात्त अननुनासिकः दीर्घ अनुदात्त अनुनासिकः दीर्घ अनुदात्त अननुनासिकः दीर्घ स्वरितः अनुनासिकः दीर्घ स्वरित अननुनासिक इदानीं प्लुतं प्रति आगच्छन्तु प्लुत उदात्त अननुनासिकः प्लुत उदात्त अननुनासिकः प्लुत अनुदात्त अनुनासिक प्लुत उदात्त अननुनासिक प्लुत स्वरित अनुनासिक प्लुत स्वरित अननुनासिक इति आहत्य तर्हि एकस्य ह्रस्वस्य षट् भेदाः दीर्घस्य पुनः षट् अनन्तरं प्लुतस्य षट् आहत्य 6 into 3 अनया रीत्या वा गण्यताम् अष्टादश भेदाः भवन्ति तर्हि किं सर्वेषाम् अपि अचाम् अष्टादश भेदाः भवन्ति वा इति प्रश्नः जायते इदानीं सर्वेषामपि अचाम् इत्युक्ते तत्र अज्वर्णाः के सन्ति अ इ उ ऋ लृ ए ओ ऐ औ इति एते तर्हि किं सर्वेषामपि अष्टादश भेदाः भवन्ति वा इत्युक्ते लिखति तदित्थम् अ इ उ वर्णानाम् अ इ उ ऋ येषां वर्णानां प्रत्येकम् अष्टादश भेदाः अकारस्य इकारस्य उकारस्य ऋकारस्य अष्टादश भेदाः भवन्ति लुवर्णस्य तु द्वादश एव कुतः तस्य दीर्घः भवति तस्य दीर्घः नास्ति लुवर्णस्य ऋलुक् इत्यत्र यः लकारः वर्तते तस्य लुकारस्य दीर्घवर्णः नास्ति अत एव होतृलुकारः इति उच्यते चेत् होतृकारः इति पुनः तत्र दीर्घः ऋकार एव भवति न तु तत्र लकारस्य दीर्घवर्णः कश्चन न विधीयते सन्धिप्रकरणे अग्रे आगमिष्यति तत्र मूलमिदमेव किम् इत्युक्ते लुवर्णस्य दीर्घभेदाः न सन्ति तर्हि लुवर्णस्य तु केवलं ह्रस्व नाम ह्रस्वभेदः भवति तर्हि ह्रस्वस्य पुनः स्वरित इत्यादि दीर्घः नास्ति पुनश्च प्लुतः भवति तावदेव अनन्तरम् एचामपि द्वादश एचाम् इत्युक्ते ए ओ ऐ औ एच् इति प्रत्याहारः किल तर्हि एचामपि द्वादश भेदाः कुतः तेषां ह्रस्वाभावात् एते संयुक्तवर्णः किल सन्ध्यक्षराणि इत्युच्यन्ते अथ एतेषां तु ह्रस्वाभावात् दीर्घप्लुतभेदः एव तत्र वर्तते भेदद्वयम् इति हेतोः एतेषामपि द्वादश भेदाः भवन्ति इति एतावत्पर्यन्तम् अचां कति भेदाः भवन्ति इति एतत् सर्वं प्रतिपादितं नाम केषाम् अचाम् अष्टादश भेदाः केषां द्वादश तत्र लुवर्णस्य विशेषः तस्य दीर्घरूपभेदः नास्ति एचां तु ह्रस्वरूपभेदः नास्ति इति ततः अनया रीत्या सर्वेषामपि अचां भेदान् निरूप्य अग्रे अणुदित् सवर्णस्य च प्रत्यय तुल्यासप्रयत्नं सवर्णम् इत्यादिकं तत्र इदानीं सवर्णसंज्ञा वक्ष्यते यतोहि
क्षणमेकम्। तत्र मध्ये केचन आयान्ति केचन निर्गच्छन्ति च, तस्मात् म्यूट् विषये क्लेशः भवति पुनः पुनः। केषाञ्चन कट् अपि भवति कदाचित्। अतः येषां मध्ये कट् जायते, डिस्कनेक्ट् भवति, यदा तैः कनेक्ट् क्रियते स्वतः म्यूट् कुर्वन्तु। एवञ्च एतावता किं जातं, भेदाः उक्ताः। इदानीं तेषां सवर्णसंज्ञा कथं भवति इति, यतोहि अणुदिस्सवर्णस्य च प्रत्ययः इति सूत्रेण अग्रे सवर्णग्राहकत्वं तेन उच्यते अ इ उ इत्यादीनां। तर्हि सवर्णग्राहकत्वं तेन सूत्रेण उच्यते चेत् सवर्णसंज्ञा केन भवति इति प्रसङ्गे इदानीं सूत्रं तावत् प्रस्तूयते। तुल्यास्य प्रयत्नं सवर्णम् इति। किं तत्र तुल्यास्य प्रयत्नं सवर्णम् इति, प्रयत्नं सवर्णम्, सवर्णसंज्ञाविधायकम् इदं सूत्रम् इति। कथं वृत्तिः वर्तते? ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इत्येतद्द्वयं यस्य येन तुल्यम् इति। यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञः स्यात् इति। तत्र तन्मिथः सवर्णसंज्ञं स्यात् इति उक्तम्। अत्र ताल्वादिस्थानम् इत्यादिकं कुत्रापि तत्र सूत्रे अस्ति वा नास्ति किल? कथं ज्ञातं? कथम् अयमर्थः आगतः इत्युक्ते विग्रहः अस्माभिः द्रष्टव्यः। तुल्यास्य प्रयत्नम् इति अस्ति किल? तत्र विग्रहः एवं भवति, तुल्यञ्च तुल्यश्च, तुल्यौ, यतोहि तुल्यौ आस्य प्रयत्नौ यस्य इति वर्णजालस्य इत्यादि रीत्या तत्र अर्थः अस्माभिः विग्रहः करिष्यते। तस्मात् आदौ तुल्यशब्देपि कथमस्ति? तुल्यञ्च तुल्यश्च तुल्यौ, आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ इति। एवं तुल्यौ आस्य प्रयत्नौ यस्य वर्णजालस्य अथवा यस्य वर्णस्य येन वर्णेन, परस्परं नाम वर्णद्वयस्य इति इत्यर्थः। यतोहि इदानीं सवर्णसंज्ञा वक्तव्या, अकारस्य आकारेण अस्ति वा इत्युक्ते अकारस्य आकारेण भवति इति नास्ति, आकारस्य अकारेणापि, नाम मिथः इति परस्परं तस्मादेव वक्तव्यम्। एवञ्च तुल्यञ्च तुल्यश्च सम्यक्तया शृण्वन्तु। कुतः इत्युक्ते पुस्तकेषु प्रायः केवलं साक्षात् तुल्यो वास्य प्रयत्नौ इत्यादिकमेव उच्यते। अतः तत्र इदं ज्ञातव्यम्, तुल्यशब्देन तत्र आस्यत्वम् अपि, नाम आस्य इत्यस्यापि तुल्यत्वम् अपेक्षते, प्रयत्नस्य उभयोरपि अपेक्षते इति हेतोः तुल्यञ्च तुल्यश्च। एकः तुल्यशब्दः आस्य इत्यस्य विशेषणम्, अपरः प्रयत्नः इत्यस्य विशेषणम्। अतः एकं नपुंसकलिङ्गे एकवारं पुल्लिङ्गे। तुल्यञ्च तुल्यश्च तुल्यौ, आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ। दर्शयामि इदानीं तत्र चार्ट् माध्यमेन तत्र दर्शयिष्यामि, पीपीटी माध्यमेन। तुल्यौ आस्य प्रयत्नौ यस्य वर्णद्वयस्य परस्परम् अथवा यस्य वर्णजालस्य तयोः सवर्णसंज्ञा भवति इत्युक्तम्। तर्हि आस्य शब्देन किं विवक्षितम्? आस्यं नाम आस्ये भवम् आस्यम् इति, शरीरावयवाद्यत् इति। आस्ये भवम् आस्यम्, आस्यं नाम मुखम् इति उच्यते। यतोहि सर्वाण्यपि स्थानानि अत्रैव किल, तस्मात् आस्य शब्देन मुखम् इति उच्यते। अतः ताल्वादिस्थानानि विवक्षितानि, यतोहि सर्वेपि शब्दाः मुखेनैव मुखादेव उच्चार्यन्ते। तथापि तत्र तत्र यदा अस्माभिः कश्चन वर्णः उच्चार्यते, जिह्वायाः तत्र अग्रभागः यत्र यत्र स्पृशति तत्तत् वर्णः, सः वर्णः तस्मात् स्थानात् उत्पद्यते इति।
केषां तत्र स्थानानि कथं तत्र इति सर्वमपि निरूपयिष्यते अनुपदमेव। इदानीं तर्हि हास्यशब्देन मुखं नाम आस्ये भवम् आस्यं शरीर अवयवाच्च इति एकं सूत्रमस्ति। यद्यपि तत्र शरीरावयवाच्च इति सूत्रेण यत् प्रत्ययः भवति ग्रन्थेषु सर्वत्रापि शरीरावयवाद्यत् इति। यद्यपि शरीरावयवाद्यत् इत्यपि एकं सूत्रं, परन्तु तत्सूत्रं कुत्र वर्तते? तस्मै हितम् इत्यधिकारे। अतः तेन सूत्रेण अत्र यत् प्रत्ययः नास्ति, शरीर अवयवाच्च इति सूत्रेण यत् प्रत्ययः। तर्हि किं ग्रन्थेषु व्याख्यानेषु यत् लिखितं तत् असाधु वा इति न। तत्र यथा तत्र हेतुः प्रदर्श्यते खलु अस्माभिः, पर्वतो वह्निमान् कस्मात् हेतोः धूमात् इति पञ्चमी तत्र प्रयुज्यते। तद्वत् अत्रापि आस्ये भवम् आस्यम् इत्यत्र यत् प्रत्ययः कस्मात्? शरीर अवयवात् इति हेतुत्वेन तत्र शरीरावयवात् इति। अतः बहवः तत्र बालमनोरमाकारेण वा मनोरमाकारेण वा सर्वत्रापि शरीरावयवात् द्यत् इति लिखितं। तत्र दोषः अनेन सूत्रेण न भवति, तत्र सूत्रं न निर्दिष्टं। तत्र तु शरीर अवयवात् नाम शरीर अवयवं भवति इति हेतोः हेतुत्वात् तत्र पञ्चमी शरीरावयवात् यत् प्रत्ययः भवति शरीरावयवाच्च इति सूत्रेण। यतोहि भवन्तः कालान्तरे व्याख्यानमपि पश्यन्ति, अतः भवतां पुनः कदाचित् भ्रमः स्यात्। अतः उच्यते व्याख्याकारस्य तत्र दोषः नास्ति, तेन सम्यगेव लिखितम्, अतः अस्माकं भ्रान्तिः न स्यात्, तदर्थम् इदम् उच्यते। एवञ्च आस्ये भवम् आस्यं प्रयत्नः नाम प्रकृष्टः यत्नः प्रयत्नः इति उच्यते। तर्हि आस्ये भवम् आस्यम् इत्युक्ते तानि तानि स्थानानि आगतानि। अतएव ताल्वादिस्थानानि इति अस्ति किल, ताल्वादिस्थानम्। अनन्तरं प्रयत्नशब्देन अत्र आभ्यन्तरप्रयत्नः स्वीकृतः। तर्हि आभ्यन्तर इति विशेषणदानेन किम् इत्युक्ते यत्नोपि द्विधा भवति। अग्रे सर्वं वक्ष्यते कौमुदीकारः। यतोहि प्रश्नः जायते किल, प्रयत्नः यदि एकविध एव यत्नश्चेत् आभ्यन्तरप्रयत्न इति किमर्थं वक्तव्यमासीत्, अथवा तस्यैव ग्रहणं सूत्रे कर्तव्यमासीत्। तुल्यास्य प्रयत्न इत्यपेक्षया तुल्यास्याभ्यन्तरप्रयत्न इति वक्तव्यमासीत्, तथा नैव उक्तम्। अतः प्रयत्नशब्देन प्रकृष्टः यत्नः इत्युच्यते। तर्हि प्रकृष्टः यत्नः नाम प्रकृष्टत्वं नाम किं? प्रकृष्टत्वं नाम उत्कृष्टत्वम्, उत्कर्षः कश्चन भवति वर्णोच्चारणे प्रयत्न तादृशः नाम यत्नः यः वर्तते अस्माकम् उच्चारणवेलायां कश्चन यत्नः अस्माभिः विधीयते, ततः मुखात् वर्णानां निस्सरणं भवति। तर्हि उत्कर्षः कीदृशः अयम् उत्कर्षः इत्युक्ते वर्णोत्पत्ति अव्यवहित प्राक्कालिकत्वरूपविशेषः। वर्णोत्पत्तिः यदा जायते ततः अव्यवहिततया विना व्यवधानेन प्राक् कालिकत्वरूपविशेषः नाम कश्चन कालः तत्र भवति, तद्रूपविशेषः तदेव वर्णोत्पत्त्यव्यवहित प्राक्कालिकत्वरूपविशेषः उत्कर्षः इति उच्यते। एवं सर्वेषां वर्णानां तथा उक्तम् अस्ति। अतः तादृशयत्नः आभ्यन्तरयत्नः इत्युच्यते। एवञ्च आभ्यन्तरयत्नः अनन्तरं ताल्वादिस्थानम् एतद्द्वयमपि यस्य वर्णद्वयस्य परस्परं समानं तयोः परस्परं सवर्णसंज्ञा भवति। अवगतम्? इदानीं तत्र प्रदर्शयामि स्क्रीन् माध्यमेन विग्रहादिकं। पश्यन्तु, तुल्यञ्च तुल्यश्च तुल्यौ, आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ, तुल्यौ आस्य प्रयत्नौ यस्य वर्णजालस्य नाम वर्णद्वयस्य यस्य वर्णस्य येन वर्णेन परस्परम् इति। अनन्तरं तत्र प्रयत्न इति वर्तते। तर्हि प्रकृष्टः यत्नः प्रयत्नः, प्रकृष्टो नाम उत्कर्षः। कः सः उत्कर्षः? वर्णोत्पत्ति अव्यवहित प्राक्कालिकत्व रूपः विशेषः उत्कर्षः इत्युच्यते। नाम
उत्पत्तेः प्राक् कश्चन यत्नः अव्यवधानेन कश्चन यत्नः भवति तादृशकालः यः भवति तस्य नाम उत्कर्षः नाम प्रकृष्टत्वम् इति नाम अवगतम् अवगतं किल सर्वैः दृष्टं स्यात् सम्यक् एवञ्च एतावता अचां विषये भेदाः तेषां सवर्णसंज्ञा नाम अनुनासिक इत्यादिकं यत् पूर्वमागतं तदपि उक्तम् अतः सर्वेपि भेदाः प्रतिपादिताः प्रतिपाद्य पुनः सवर्णसंज्ञापि उक्ता तर्हि सवर्णसंज्ञायाः कथनविधायां तुल्यास्य प्रयत्नं सवर्णमिति सूत्रे ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इत्येतद् तुल्यं यस्य वर्णद्वयस्य तत्सवर्णसंज्ञं स्यादिति उक्तं परन्तु ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः इत्यादिकं तु नोक्तं किल एतावता कथम् अस्माभिः ज्ञायते पश्यन्तु क्रमः कथमस्ति कौमुदिकारस्य सूक्ष्मदृष्टिः तत्र द्रष्टव्या कथं सूक्ष्मदृष्टिः झटिति यदा तुल्यास्य प्रयत्नं प्रथमतः एवमेव क्रियमाणमस्ति यदा यदुच्यते तस्य प्रसङ्गः आयाति तर्हि कथमिदं ज्ञायते झटिति तदुत्तरं तद्विधायकं सूत्रं वा तत्सम्बद्धं वाक्यम् आगच्छति अतः इदानीमपि तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र ताल्वादिस्थानम् इत्युक्तं तर्हि कस्य वर्णस्य कुत्र स्थानमिति एतावता नैव प्रतिपादितम् आभ्यन्तरप्रयत्नविषयेपि न प्रतिपादितम् अतः इदानीम् आदौ तावत् ताल्वादिस्थानमिति आगतमिति कारणात् स्थानं कस्य इति उच्यते एवं तर्हि पश्यन्तु क्रमेण उच्यते तत्र कवर्गः आदौ भवति ततः चवर्गः तद्रीत्या क्रमेण तेन निर्दिश्यते अकुह विसर्जनीयानां कण्ठः इति कु इत्यनेन कवर्गः उच्यते अन्ये च केचन वर्णाः के तत्र अकारः अकुह विसर्जनीय विसर्जनीयानां कथं तत्र सर्वत्रापि समासः वक्तव्यः कथम् अश्च कुश्च हश्च विसर्जनीयश्च अकुह विसर्जनीयाः तेषाम् अकुह विसर्जनीयानां किं स्थानं कण्ठः कण्ठस्थानं भवति ततः इचु यशानां तालु इचु यशानां तालु अत्रापि इश्च चुश्च चुश्च इत्युक्ते चवर्गः चवर्गः सम्पूर्णः आगति च छ ज ज सर्वत्रापि तथैव चवर्गः इश्च चुश्च यश्च शश्च इचुयशाः तेषाम् इचुयशानां किं स्थानं तालुस्थानम् अनन्तरं ऋटुरषाणां मूर्धा तत्र ऋ इति वर्तते किल यथा पितृ मातृ धातृ इति शब्दाः भवन्ति तेषाम् एकवचनं कथं धाता माता पिता इति किल तद्वत् तत्रापि ऋ इत्यस्य आ इति वक्तव्यं विग्रहवेलायां तत्र अश्च इश्च इत्यादिकम् अत्र आच आच तुश्च रश्च शश्च ऋटुरषाः तेषां ऋटुरषाणां किं स्थानं मूर्धा इति मूर्धस्थानं भवति एवम् अनन्तरं लुतुलसानां दन्ताः लुवर्णः ऋलुक् इत्यत्र यः लुकारः उक्तः तस्य कथं वक्तव्यं तर्हि इत्युक्ते तत्रापि लुकारस्यापि तथैव धातृवदेव रूपाणि भवन्ति खलु गम्लु शब्दः गम्ला इति तर्हि तद्वत् अत्रापि आच इत्येव विग्रहः वक्तव्यः एवम् आच तुश्च लश्च सश्च लुतुलसाः तेषां लुतुलसानां दन्ताः इति दन्तस्थानम् इति तर्हि अत्र किञ्चित् जागरूकतया द्रष्टव्यं दन्तस्थानं भवति इत्युक्ते नाम मया किम् उक्तं
यदा अस्माभिः वर्णः उच्चार्यते, वर्ण उच्चारणात् प्राक् कश्चन यत्नः क्रियते तदानीं जिह्वा तत्तस्थाने स्पृशति, टच् भवति। इदानीं दन्त नाम लकारः तकारः इति उच्यते चेत् किम्, इदानीं दन्तेन साकं जिह्वायाः स्पर्शः नास्ति, दन्तमूलस्थानं तत्र विवक्षितं, यतः दन्ताः उत्पद्यन्ते। भवन्तः अपि उच्चार्य पश्यन्तु। इदानीं यदि दन्तेन साकं जिह्वा स्पृशति तर्हि त इति उच्चारणं न भवति, त् इति किमपि स्यात्। यदा दन्तस्य मूलभागे जिह्वायाः स्पर्शः भवति तदानीं त इति सम्यक्तया उच्चारयितुं शक्यते। अतः दन्त इत्यनेन दन्तमूलस्थानम् उक्तं। दन्तानाम् उद्भवः यतः भवति तद् मूलस्थानं तत्र विवक्षितमस्ति। अन्यथा येषां तावत् ये भग्नदन्ताः सन्ति तेपि उच्चारयन्ति किल, यद्यपि तेषाम् उच्चारणे कश्चन क्लेशस्तु जायते, ईषत् अनुभूयते अस्माभिः, तथापि मूलस्थानमेव अत्र विवक्षितं। यदि तेषां भग्नदन्तानां यदा दन्ताः एव न सन्ति तर्हि तवर्गः तैः सर्वात्मना उच्चारयितुमेव न शक्यते, एवं किल। अतः दन्त इत्यनेन मूलस्थानं दन्तमूलस्थानं विवक्षितम् इति ज्ञातव्यम्। ततः उपूपद्मानीयानाम् ओष्ठौ इत्युक्तं। कथम्? उश्च पुश्च उपद्मानीयश्च। उपपद्मानीयाः तेषाम् उपपद्मानीयानाम् ओष्ठौ इति। तत्र ओष्ठ इति न ओष्ठौ इति द्वयमपि मिलित्वा भवति, एवम् ओष्ठौ इति। अनन्तरं ञमगणनानां नासिका च। यमगणनानां नासिका च। एतद् कवर्गः इत्यादिकं कथं सिद्धम् इति कश्चन प्रश्नः अत्र केनचित् उद्भावितः। तस्य कः अर्थः इत्युक्ते उत्तरं किं नाम, पूर्वमपि सिद्धमेव आसीत् खलु एतत् सर्वं। पाणिनेः प्रागपि एतत् सर्वं सिद्धमेव आसीत्। किं तदानीं तत्र शब्दाः नासन् वा, व्याकरणानि नासन् वा? केषाञ्चन सिद्धानामपि अत्र खलु अन्वाख्यानं भवति। अतः कवर्गादिकं सर्वं सिद्धमेव। तत्र वर्णसमाम्नायस्तु सिद्ध एव आसीत्, क ख ग घ ङ इति। अवगतम्? एवञ्च लृ इति वक्तव्यं। तत्र लृ इति केचन कथयन्ति, तत्र लृ यतोहि अयं लकारात् लकारस्य उपरि ऋकारः इति तथा नास्ति। तथा सति लृ इति वक्तव्यमासीत्। तर्हि तस्य पुनः पृथक् उच्चारणस्य नाम पृथक् वर्णस्य अपेक्षा एव नासीत्। लकारस्य उपरि ल इति वर्तते, तत्र ऋकार इति मात्रा उच्यताम्, परन्तु अयं भिन्न एव कश्चन विलक्षणः वर्णः भवति लृ इति। अत एव ऋलक् इति उच्यते। एवञ्च प्रकृते उपपद्मानीयानाम् ओष्ठौ, ततः ञमगणनानां नासिका च। ञमगणन इति यश्च मश्च ङश्च नश्च नश्च यमगणनाः तेषां यमगणनानां नासिका च। नासिका च नाम नासिका इति स्थानं च इत्यनेन तत्तद् वर्गस्य नाम इदानीं ञकारः वर्तते, सः चवर्गीयः भवति, तस्य स्थानं किं? तालुस्थानम्। एवं तर्हि तालुस्थानं भवति इति हेतोः तदपि अत्र चकारेण सङ्ग्रह्यम्। एवञ्च ञकारस्य नासिका तालु एतदुभयम्। मकारस्य तर्हि नासिकास्थानमपि अस्ति, उपोद्मानीयानाम् ओष्ठौ इति तत् पवर्गीयः भवति इति हेतोः ओष्ठस्थानमपि अस्ति। एवं तर्हि ओष्ठौ नासिका च मकारस्य, तद्रीत्या सर्वत्र ज्ञातव्यम्। ञम ङकारः कवर्गीयः, तर्हि कण्ठस्थानं नासिका च, एवं कण्ठनासिका, यमगणनानां नासिका च इति सर्वत्र ज्ञातव्यं। तत्तद्वर्गस्य अपि तत्र ग्रहणं भवति। अनन्तरम् एदैतोः कण्ठतालु इति अस्ति। एदैतोः, एदैतोः नाम एच्य ऐच्य, एदैतोः एदैतौ इति। एच्य ऐच्य एदैतौ
तयोः एदैतोः इति समासः। कंठतालु, कंठश्च तालु च, कंठतालु अत्र प्राण्यङ्गम् अस्ति इति हेतोः एकवद्भावः भवति नपुंसकत्वं, तस्मात् कंठतालु इति। एवमेव ओदौतो, ओदौतोः कंठोष्टम् इति अस्ति। ओच्य औच्य, अत्र सर्वत्रापि औत् ऐत् इति एत् ऐत् इति तपरकरणं तावत् तपरकरणस्य फलम् अग्रे वक्ष्यते, नाम तन्मात्राकालिकस्य ग्रहणं तदर्थम् अत्र नास्ति, स्पष्टार्थमेव, नाम मध्ये उच्चारणे क्लेशः, नाम ए ऐ इति उभयोः तत्र पुनः ए च ऐ च इति उच्यते चेत् पुनः तत्र सन्धि इत्यादिकं भवति चेत् क्लेशः भवति, एकारस्य अयादेशः स्यात् इत्यादि रीत्या। तर्हि तत्र स्वरूपस्य उच्चारणं नाम स्वरूपज्ञानाय क्लेशः भवति इति हेतोः तत्र तपरग्रहणं स्पष्टार्थं, नाम एच्च ऐच्च तद्वद् ओच्च औच्च ओदौतौ ओ दौतौ तयोः ओदौतोः कंठोष्टम् इति। कंठश्च ओष्ठौ च कंठोष्टमत्रापि प्राण्यङ्गत्वात् किं कृतम्, एकवद्भावः कृतः। अनन्तरं वकारस्य दन्तोष्ठं व इति वर्तते, तस्य दन्त ओष्ठ इति, दन्ताश्च ओष्ठौ च दन्तोष्ठम्। अनन्तरं जिह्वामूल्यस्य जिह्वामूलं, जिह्वामूल्यस्य, तद् जिह्वामूलं नाम किम् इत्युक्ते अग्रे वक्ष्यते। जिह्वामूलं नाम किं भवति, के वर्णाः, एवं उपध्मानीय वर्णाः अपि के भवन्ति, उपध्मानीयानां तत्र नासिका तु अनुस्वारस्य इति एतादृशरीत्या स्थानानि उक्तानि। तर्हि ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इति आगतं किल, तर्हि स्थानविषये उक्तम् इति स्थानविवेकः। यत्नविषये किम्, आभ्यन्तरयत्नः इति यदा उच्यते तर्हि अवश्यं प्रश्नः जायते, इतोपि तत्र यत्नशब्देन किमपि वाच्यमस्ति वा, तत्सत्यम्। अतः तद् लिखति यत्नो द्विधा आभ्यन्तरो बाह्यश्च इति। तद्विषये श्वः ज्ञास्यामः। इदानीं तु पुनः संग्रहाय अद्य ये ये विषयाः प्रतिपादिताः तेषां पुनः निर्वचनं क्रियते। प्रथमतः अस्माभिः तत्र ह्रस्वदीर्घप्लुत इत्येतेषां त्रयाणामपि उदात्त अनुदात्त स्वरित भेदाः भवन्ति। तत्र उदात्त अनुदात्त भेद विषये यः प्रतिपादितमासीत्, स्वरित इति यः कश्चन भेदविशेषः तस्मादारभ्य अद्य उक्तं, नाम आदौ तस्य स्वरूपं ज्ञातं। तर्हि एकस्मिन्नेव वर्णे उदात्तत्वधर्मोऽपि भवति, अनुदात्तत्वधर्मोऽपि भवति। सः वर्णः स्वरितसंज्ञकः भवति इति हेतोः कियत्पर्यन्तम् उदात्तत्वस्य उच्चारणं, कियत्पर्यन्तम् अनुदात्तत्वम् इत्युक्ते अग्रिमसूत्रमासीत् तस्यादित उदात्तम् अर्धरस्वम् इति। अतः तस्य नाम स्वरितस्य आदितः अर्धम् उदात्तं बोध्यं, परिशेषात् उत्तरार्धं यद् अवशिष्टं तदनुदात्तम् इति। तर्हि श्रवणं कथं स्पष्टं ज्ञायते, कुत्र उदात्तत्वं कुत्र अनुदात्तत्वम् इत्युक्ते एतादृशस्य अनुदात्तस्य यदा परत्वेन उदात्तस्वरितत्वम्, उदात्तम् अथवा स्वरितः, उदात्तः अथवा स्वरितः वर्णः यदि प्रयुज्यते तदानीं स्पष्टतरा प्रतीतिः भवति अनुदात्तश्रुतेः। एतादृशश्रुतिः प्रातिशाख्येषु प्रसिद्धा वर्तते इति। क्वोश्वारथानां नये राः शतचक्रं योह्यः अग्निमीळे पुरोहित इत्यादिषु तत्र प्रतिपादितम् उदात्तश्रुतिः कुत्र कथं वर्तते इति तत्र प्रतिपादितम्। एतावता तर्हि स्वरितभेदेन मिलित्वा ह्रस्वदीर्घप्लुत इति त्रयः भवन्ति इति हेतोः 3 into 3 9 नवभेदाः सञ्जाताः। तदुक्तं च नवविधोऽपि पुनः अनुनासिक अननुनासिक भेदाभ्यां द्विधा। तर्हि अनुनासिक अनुनासिक इति कथम् आगतम् इत्युक्ते आदौ एव तत्र प्रतिज्ञायां यथा लण्सूत्रे अकारः भवति, प्रतिज्ञानुनासिक्याः पाणिनीयाः, अतः लण्सूत्रे अकारः अनुनासिकः भवति इति हेतोः तस्य इत्संज्ञा उक्ता आसीत्। तर्हि अनुनासिकभेदः अपि अस्ति, तर्हि अननुनासिकभेदोऽपि भवति इति तद्रीत्या पुनः द्वेधा भवति चेत् 9 into 2 18 भेदाः भवन्ति अचां। तर्हि किं सर्वेषाम् अचाम् 18 भेदाः भवन्ति वा? नैव।
तत्र अ इ उ ऋ एतेषां वर्णानाम् 18 भेदाः। लुवर्णस्य तु 12। कुतः? तस्य दीर्घरूपभेदः नास्ति। एचामपि नाम ए ऐ ओ औ इति एतेषां चतुर्णां ह्रस्वरूपभेदः नास्ति इति हेतोः ह्रस्वाभावात् अत्रापि 12 भेदाः भवन्ति इत्युक्तम्। एतत् सर्वम् उक्त्वा 18 भेदान् प्रतिपाद्य अनुनासिक संज्ञा केन भवति इति न ज्ञातमासीत्। यतोहि अनुनासिक अनुनासिक भेदः भवति इति प्रतिपादितं। तर्हि झटिति ज्ञातव्यम् अनुनासिक संज्ञा केन सूत्रेण इत्युक्ते झटिति सूत्रं तत्र उपन्यस्तं। मुखनासिका वचनोनुनासिकः। तत्र मुखसहिता नासिका इति एतादृश विग्रह किमर्थः स्वीकर्तव्यः एतत् प्रतिपाद्य शाकपार्थिवादि समासः तत्र भवति। अनन्तरं यदि तत्र द्वन्द्वसमासः स्वीक्रियते मुखञ्च नासिका च इति, तर्हि मुखनासिक इति ह्रस्वः स्यात्। यतोहि द्वन्द्वश्च प्राणितुर्यसेनाङ्गानाम् इति सूत्रेण एकवद्भावः नपुंसकत्वम् उच्यते चेत् ह्रस्वो नपुंसके प्रातिपदिकस्य इति मुखनासिका इत्यत्र आकारस्य ह्रस्वः भवति, मुखनासिक इति जायते। मुखनासिका वचनः इति सूत्रे वर्तते, तद् न सङ्गच्छते निर्देशः इति हेतोः। यत्र मुखसहितनासिका मुखनासिका मुखनासिकया वचनः मुखनासिका वचनः कर्तृकरणे कृता बहुलम् इति समासः। एतत् सर्वम् उक्तम्। अनन्तरम् एवम् उक्त्वा अग्रे अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण सवर्णग्राहकत्वम् उच्यते अयु इत्यादीनां वचनं। तर्हि सवर्णसंज्ञा वक्तव्या भवति ततः प्राक्। सवर्णग्राहकत्वम् उच्यते चेत् सवर्णसंज्ञा ततः प्राक् प्रतिपादनीया इति हेतोः तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं सवर्णसंज्ञाविधायकम् आनीतं। तस्य व्याख्यानं च कृतं। तत्र ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इत्येतद् द्वयं यस्य येन तुल्यम् इति। तर्हि ताल्वादिस्थानम् इति अर्थः कथं लब्धः इत्युक्ते आस्य शब्देन तत् ज्ञायते। आस्ये भवम् आस्यम्। अनन्तरम् आस्य प्रयत्न आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ। आस्य प्रयत्नौ नाम तुल्यौ आस्य प्रयत्नौ इति विग्रहः कृतः। तस्मात् तुल्यौ इति कथम् इत्युक्ते एकः तुल्यशब्दः आस्य इत्यस्य अपरः प्रयत्न इत्यस्य विशेषणम् इति हेतोः तुल्यञ्च तुल्यश्च तुल्यौ आस्यञ्च प्रयत्नस्य आस्य प्रयत्नौ इति तद्रीत्या तत्र विग्रहः प्रदर्शितः। अनन्तरम् इदानीं केनचित् प्रश्नः कृतः आच लुवर्ण तत्र आच नाम लुतुलसानां दन्ता इत्यत्र कथं विग्रहः वक्तव्यः इत्युक्ते आच इति रीत्या वक्तव्यं। यतोहि तत्र धातृशब्दः वर्तते, मातृशब्दः, पितृशब्दः वर्तते। तर्हि एकवचनं धाता माता पिता इति भवति किल। तद्वत् अत्र ऋ इति वर्तते चेत् ऋटुरषाणां मूर्धा इत्यत्रापि आच तुश्च एवं तत्र लुतुलसानां दन्त इत्यत्र आच तुश्च इति एतादृशरीत्या विग्रहः वक्तव्यः। एवञ्च ताल्वादिस्थानं तत्र कथं ज्ञायते कस्य कुत्र स्थानम् इति हेतोः अग्रे झटिति अनुपदमेव अकुहविसर्जनीयानां कण्ठः इत्यारभ्य तत्र वर्णानां स्थानानि उक्तानि। नासिका अनुस्वारस्य तत्र अनुस्वारः कश्चन वर्णः तस्य नासिका इति भवति। एतावत्पर्यन्तम् उक्त्वा प्रयत्न आभ्यन्तरप्रयत्नश्च यस्य येन तुल्यम् इति उक्तमासीत्। तर्हि प्रयत्नविषये इतः परं वक्ष्यते श्वः। ततः आरभ्य वक्ष्यामः। अस्तु, धन्यवादाः सर्वेभ्यः। भवतु, श्वः मिलामः पुनः अस्मिन्नेव समये।